असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः
असौ नासावंशः तुहिनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटे त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः
सावंशः तुहिनगिरिवंशध्वजपटे त्वदीयो निदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटे त्वदीयो निदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः असौ नासावंशः तुहिनगिरिवंशध्वजपटे त्वदीयो निदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः